अथ श्रीमत्सुंदरकांडे सप्तम सर्ग सवेश्वजालं बलवान् ददर्श व्यासक्त वैदूर्य सुवर्ण जालं यथा महत् प्रावृषि मेघजालं विद्युत्पिनद्धं सविहंगजालं निवेशनानां विविधाश्च शालाः प्रधान शंखायुध चापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्म्याद्रिषु चन्द्रशालाः गृहाणि नाना वसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श सबलार्जितानि तानि प्रयत्नाभि समाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लंकाधिपतेर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारी प्रवेकैरिव दीप्यमानं तटिद्भिरम्भोदवदर्च्यमानं हंस प्रवेकैरिव वाह्यमानं श्रियायुतंखे सुकृतां विमानं यथा नगाग्रं बहुधातुचित्रं यथा नभश्च ग्रहचन्द्रचित्रं ददर्श युक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृता पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयन्नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाभिमानं कृताश्च वैडूर्यमया विहंगाः रूप्यप्रवाळैश्च तथा विहंगाः चित्राश्च नाना वसुभिर्भुजङ्गाः जात्यानुरूपास्त्वरगाः सुभाङ्गाः प्रवाळजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्तिपक्षाः कृता विहंगास्सु मुखास्सु पक्षाः नियुज्यमानास्तु गजास्सु हस्ताः सकेसरास्तोत्पलपत्रहस्ताः बभूव देवी च कृतासु हस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनम् सविस्मयो नगमिव चालु शोभनम् पुनश्च तत्परम सुगन्धि सुन्दरम् हिमाक्यये नगमिव चालु कन्दरम् ततः सत्तां कविरभिपत्य पूजिताम् चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यत्ताम् जनकसुताम् सुपूजिताम् सुदुःखितः पतिगुणवेगनिर्जिताम् ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुताम् सुवर्त्मनः अपश्यतो अभवदतिदुःखितम् मनः सुचक्षुषः प्रविचरतो महात्मनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे सप्तमः सर्गः।